अस्यां संस्कृत ईपीजी पाठशालायां भवतां सर्वेषां स्वागतमस्ति। मम नाम श्रीरमण शर्मा। अहं काञ्ची कामकोटिपीठस्य वेदशास्त्र अध्यापकः अस्मि। अद्य अस्मिन् पाठे वयं तैत्तिरीयप्रातिशाख्यस्य वर्णविशेषलक्षणम् इति एतं विषयं परिशीलयिष्यामः। एषः अस्ति अस्य प्रस्तावस्य द्वितीयः प्रबन्धः। तैत्तिरीयप्रातिशाख्ये वर्णसामान्यलक्षणं कथम् उक्तम् इति अयं विषयः पूर्वम् अस्माभिर्निरूपितः। तत्र अनुप्रदानम् आनुनासिक्यम् इति द्वयोः धर्मयोः प्रतिपादनं कृतम्। एतौ द्वौ धर्मौ सर्वेषां वर्णानामपि साधारणो भवतः इत्यतः तयोः पूर्वं प्रतिपादनं कृतं। तत्र शास्त्रान्तरे यः बाह्यप्रयत्नः प्राणशब्देन च यः उच्यते तयोर्द्वयोः अनुप्रदानम् इति, अपि च अनुनासिक्यम् इत्यस्य धर्मस्य पूर्वं निरूपणं कृतम्। अधुना स्वरव्यञ्जनभेदेन वर्णानां विशेषलक्षणानि कीदृशानि भवन्ति इत्ययं विषयः अत्र निरूप्यते। तथा हि व्यञ्जनानां तावत् स्थानं करणम् इति इयं व्यवस्था अतीव स्पष्टा भवति। एकम् अङ्गं सव्यापारम् अन्यस्मिन् अङ्गे स्पर्शनं करोति। स्वराणां विषये तु एवं स्पष्टतया स्थानकरणस्वरूपं वक्तुं न शक्यमस्ति। यद्यपि स्वरेष्वपि स्थानकरणव्यपदेशः वर्तते, तथापि तेषां स्वरूपनिरूपणं विलक्षणतया कर्तव्यम् अस्ति। स च विषयः अस्मिन् पाठे प्रतिपादयिष्यते। तदुपरि कालविषयः, तन्नाम मात्रानिर्णयः इत्यादिविषयोपि अस्मिन् द्वितीये पाठे प्रतिपादयिष्यते। तैत्तिरीयप्रातिशाख्यकारः द्वितीये अध्याये वर्णानां विशेषलक्षणानि उक्तवान् अस्ति। तत्र यद्यपि प्रथमं स्वराणां निरूपणं कृतं, तथापि बोधसौकर्यार्थम् अस्माभिः इदानीं व्यञ्जनानां स्वरूपनिरूपणं प्रथमतया क्रियते। तत्र स्थानकरणयोः लक्षणम् एवम् उक्तमस्ति यत् यत्र स्पर्शयति तत् स्थानं, येन स्पर्शयति तत् करणम् इति। यथा उदाहरणार्थं त इति तकारस्य उच्चारणवेलायां जिह्वायाः अग्रभागेन स्पर्शनं क्रियते, तच्च दन्तेषु स्पर्शनं क्रियते इति इदं सर्वेषाम् अस्माकं स्पष्टतया प्रत्यक्षतया ज्ञायते एव। तद्वत् प्रतिवर्णं प्रतिव्यञ्जनवर्णं कस्य कस्य अङ्गस्य कस्मिन् कस्मिन् अङ्गे स्पर्शनं भवति इति अयं विषयः इदानीं वक्ष्यते। तत् प्रस्तावमुखेन किञ्चिदुच्यते। तस्य प्रातिश्रुत्कानि भवन्ति उरः कण्ठः शिरो नासिके मुखम् इति संक्षेपेण येषाम् अङ्गानां वर्णोत्पादने व्यापारो वर्तते तेषाम् अङ्गानाम् उद्देशः कृतः। परन्तु तत्र विशेषतया यानि अङ्गानि वक्ष्यन्ते तानि चित्ररूपेण प्रदर्शितानि। पूर्वम् आनुनासिक्यस्य प्रतिपादनसमये अस्माभिः आस्यबिलं नासिकाबिलम् इति द्वयं वर्तते। तत्र च आस्यबिलनासिकाबिलयोर्मध्ये यत् सन्धानमस्ति तस्य नासिकास्थानम् इति व्यपदेशः इत्यादिकमुक्तं। तत्र आस्यबिलस्य अधोभागे तावत् अधरोष्ठः जिह्वा इति अङ्गद्वयं वर्तते इति एतत्तु स्पष्टमेव अस्ति। आस्यबिलस्य उपरि भागे च उत्तरोष्ठः उत्तरदन्ताः अपि च आस्यस्य उपरि चर्मभित्तिः इति एते भागाः सन्ति इत्यपि सर्वेषाम् अस्माकं स्पष्टमेव वर्तते। तत्र आस्यबिलस्य उपरि भागे यः भागः चर्मभागः वर्तते तस्य सर्वपश्चात्तमः अवयवः अत्र प्रातिशाख्ये हनूमूलम् इति शब्देन उच्यते। वस्तुतः अत्र हनूमूलं नाम बहिरेव भवति, परन्तु पूर्वं यथा कण्ठस्य विषये उक्तं तथा अत्रापि हनूमूलमिति शब्देन अस्य अन्तः यः चर्मभित्तेः भागः जिह्वायाः उपरि आस्यबिलस्य उपरि यः वर्तते स एव विवक्षितः। अतश्च तस्य इह प्रातिशाख्ये हनूमूलम् इति व्यपदेशः। आधुनिकाः एतस्य स्निग्धतालु इति व्यपदेशं कुर्वन्ति। कुतः स्निग्धतालु इत्युच्यते इति चेत् तत्र अङ्गुल्यग्रस्य प्रयोगेण अस्माभिः ज्ञातुं शक्यते
यत् सः भागः मृदुः भवति इति। ततः पुरस्तात् यः कठिनः अस्थियुक्तः भागः अस्ति सः तालु इति शब्देन उच्यते। ओष्ठौ द्वौ बहिर्वर्तमानौ प्रसिद्धौ एव, दन्ताश्च प्रसिद्धाः, तत्र उत्तरदन्तानामेव वर्णोच्चारणे उपयोगः क्रियते। दन्तेभ्यः प्रत्यक् तालुनः पुरस्तात्, जिह्वायाः दन्तेभ्यः पृष्ठतः किञ्चित् उपरिभागेन यदि स्पर्शनं क्रियते तत्र यः अवयवः वर्तते तस्य बर्स्वाः इति संज्ञा अत्र प्रातिशाख्ये प्रयुक्ता, वेदेपि सः शब्दः वर्तते। अन्येषु प्रातिशाख्येष्वपि तस्य शब्दस्य प्रयोगः दृश्यते, यद्यपि तथा लोके अयं शब्दः न प्रसिद्धः। एतानि अङ्गानि अथवा एते अवयवाः ये सन्ति एतेषां प्रत्येकं वर्णेपि व्यापारः इतः परं वक्ष्यते। तथा हि प्रथमतया कवर्गस्य निरूपणम् एवं क्रियते। जिह्वामूलेन हनूमूले कवर्गे स्पर्शयति इति सूत्रं भवति। जिह्वायाः पृष्ठभागः मूलम् इति अत्र उच्यते। तेन उपरि यः भागः तस्मादुपरि वर्तते तस्मिन् हनूमूलभागे स्पर्शनं क्रियते, कवर्गे कर्तव्ये। ततः परम् इदानीम् अन्येषु शास्त्रेषु कदाचित् कवर्गस्य कण्ठस्थानम् इति उच्यते, परन्तु पाणिनीयशिक्षायामपि जिह्वामूले तु कुः प्रोक्तः इति जिह्वायाः मूलभागेन स्पर्शनं क्रियते इति तु स्पष्टतया तत्रापि उक्तमस्ति। तस्य च जिह्वामूलस्य अत्र विद्यमाने कण्ठे स्पर्शनं नाम नैव शक्यमस्ति। अतः तत्र कवर्गस्य कण्ठस्थानम् इति यदुक्तं तत् प्रायिकम् इत्येव मन्तव्यमस्ति। अतः कण्ठस्य निकटे इति वा कथञ्चित् समाधेयं भवति। जिह्वामूलोपलक्षितः यः उपरि भागः वर्तते तस्मिन्नेव कवर्गे स्पर्शनम् इत्यत्र नास्ति संशयः। एतच्च सर्वप्रत्यक्षवेद्यमस्ति। ततः परं चवर्गे पुरस्तात् किञ्चित् आगम्यते। अयं हि विशेषः वर्तते संस्कृतभाषायां, यद्व्यञ्जनानां या आनुपूर्वी वर्गक्रमः यः वर्तते, कवर्गः, चवर्गः, टवर्गः, तवर्गः, पवर्गः इति, अत्र क्रमेण पृष्ठतः आरभ्य पुरोभागं यावत् आगमनं भवति। जिह्वायाः मूलभागेन हनुमूले स्पर्शनमुक्तम्। इदानीं जिह्वायाः मध्यभागेन तालुनि स्पर्शनं भवति। तालुनि जिह्वामध्येन चवर्गे इति सूत्रं भवति। तस्य च जिह्वामध्यभागः यः स्थूलः वर्तते तस्य भागस्य उपरि तालुनि स्पर्शनं भवति चवर्गे। इदानीम् आधुनिकभाषायां तु च इत्यादिना जिह्वायाः अग्रभागेन इव उच्चारणं क्रियते, परन्तु शास्त्रतः ततोपि पृष्ठभागेन जिह्वायाः मध्यभागेनैव स्पर्शनं कर्तव्यम् इति तु शास्त्रं बोधयति। अपि च ततः परं जिह्वाग्रेण प्रतिवेष्ट्य मूर्धनि टवर्गे इति अग्रिमं सूत्रं भवति। जिह्वायाः यः अयम् अग्रभागः वर्तते तस्य भागस्य प्रतिवेष्टनं नाम वक्रीकरणं कर्तव्यम् अस्ति। कुतः इति चेत् यत्तत्र तेन स्थानं स्प्रष्टव्यम् अस्ति तत् स्थानं किञ्चित् उपरि वर्तते, पृष्ठतः वर्तते। अतः तस्य स्पर्शनार्थं जिह्वायाः एवं वक्रीकरणं कृत्वा, यथा वा गजः एवं शुण्डायाः वक्रीकरणं करोति एवं जिह्वाग्रस्य वक्रीकरणं कृत्वा उपरि स्पर्शनं कर्तव्यमस्ति। तत्र च टवर्गस्य उच्चारणं भवति। एवं जिह्वाग्रेण स्प्रष्टुं शक्यानाम् अवयवानां सर्वोपरि विद्यमानत्वादेव अत्र उपलक्षितस्य अवयवस्य मूर्धा इति संज्ञा भवति। न तु अयं मूर्धा यः लोकप्रसिद्धः सः अत्र टवर्गस्य स्थानं नैव भवति इति तु स्पष्टमेव वर्तते। ततः परं जिह्वायाः तेनैव अग्रभागेण, परन्तु ऋजुभूतेन अग्रभागेण उत्तरदन्तेषु अथवा उत्तरदन्तेभ्यः किञ्चित् प्रत्यक् उत्तरदन्तमूलेषु स्पर्शनं क्रियते तवर्गे इति। जिह्वाग्रेण दन्तमूलेषु तवर्गे स्पर्शनम् इति। अतः एतावत्पर्यन्तं यानि अङ्गानि उक्तानि तत्र अधो विद्यमानः अवयवः तन्नाम जिह्वायाः मूलं, मध्यम् अथवा प्रतिवेष्टितं जिह्वाग्रम् अथवा ऋजुभूतं जिह्वाग्रम् इति यानि एतानि अङ्गानि वर्तन्ते अथवा जिह्वायाः ये अवयवाः वर्तन्ते
ते अवयवाः एतेषु पूर्वोक्तेषु वर्णेषु करणरूपेण कार्यं कुर्वन्ति। यतः येन स्पर्शयति इति साधननिर्देशः क्रियते। तत्रैव उपरिभागे विद्यमानाः ये अवयवाः यथा हनूमूलं, तालु, मूर्धा, उत्तरदन्ताः इति एते अवयवाः तावत् स्वस्थाने एव तिष्ठन्ति। एतेषां यः कोऽपि चलनं व्यापारः न भवति। अतः अधोभागे विद्यमानेन अङ्गेन अथवा अवयवेन उपरिभागे विद्यमानस्य अङ्गस्य अथवा अवयवस्य स्पर्शनं क्रियते इत्यतः यत्र स्पर्शयति, यस्मिन् निश्चले स्थाने करणेन स्पर्शयति तत् स्थानम् इति एतद् लक्षणं तु उपरिभागे विद्यमानेषु अवयवेषु सम्यक् सम्बध्यते एव। अतः परं पञ्चमस्य वर्गस्य प्रतिपादनं भवति ओष्ठाभ्यां पवर्गे इति। इदानीं पवर्गः फ इत्यादिरूपः यः वर्तते तत्र ओष्ठाभ्यां स्पर्शनं क्रियते इति केवलं तृतीयान्तनिर्देशः वर्तते। परन्तु ओष्ठाभ्याम् इति क्रियमाणे ओष्ठाभ्यां कुत्र स्पर्शनं क्रियते इति तु सूत्रकारेण नोक्तं, वक्तव्यमपि नास्ति। सम्प्रदाये स्पष्टतया ओष्ठाभ्यां परस्परस्मिन् स्पर्शः क्रियते इति वर्तते एव। अतः ओष्ठाभ्याम् इति यः एषः निर्देशः वर्तते अत्र उभयोरपि ओष्ठयोः व्यापारः वर्तते इति एतद् द्योत्यते। कस्मिन् स्पर्शनं क्रियते इति तु उभयोरपि ओष्ठयोः स्पर्शनं क्रियते इत्येव। अतः अत्र केवलम् अधरोष्ठस्य करणत्वम् उत्तरोष्ठस्य स्थानत्वम् इत्येवं वक्तुं नैव शक्यते। उभयोरपि ओष्ठयोः अत्र स्थानत्वं करणत्वं च अवश्यं वर्तते। एवं क्रमेण सर्वेषां स्पर्शवर्गाणां निरूपणं कृतं भवति। एतत् प्रसङ्गेन ऊष्मवर्णानामपि निरूपणं करिष्यामः। यद्यपि सम्प्रदायक्रमेण अन्तस्थवर्णाः आगताः तथापि बोधसौकर्यार्थम् ऊष्मवर्णान् वदिष्यामः। तत्र सूत्रकारः वदति स्पर्शस्थानेषु ऊष्माणः आनुपूर्व्येण करणमध्यं तु विवृतम् इति। पश्यन्तु, एतावत्पर्यन्तम् अनेन अवयवेन अत्र स्पर्शनं क्रियते इत्येव उक्तं। तत्र अविशेषात् तेन अवयवेन सम्पूर्णेन इत्यर्थः ज्ञायते। कुतः एवमुच्यते इति चेत् इदानीं पश्यन्तु, ऊष्मवर्णेषु करणमध्यं तु विवृतम् इत्युच्यते। करणं यद्वर्तते तस्य मध्यभागः तत्र विवृतो भवति, स्पर्शनं न करोति इत्ययम् अर्थः प्रतीयते। अत एव एतेषां वर्णानाम् ईषद्विवृतं प्रयत्नः इति शास्त्रान्तरे उक्तं भवति। वस्तुतश्च शास्त्रान्तरे यः आभ्यन्तरप्रयत्नः इत्युच्यते तस्य इह शास्त्रे संसर्गः इत्याख्या भवति। तत्र च एतावत्पर्यन्तं पूर्वं ये स्पर्शवर्णाः उक्ताः तेषु अविशेषात् सर्वेण अङ्गेन स्पर्शनं क्रियते इति कारणेन तेषु स्पृष्टं संसर्गः इत्येव उच्यते। तत्र स्थानकरणयोर्यः सम्बन्धः वर्तते स एव संसर्गः इत्युच्यते। अतः सम्पूर्णतया स्पर्शनं क्रियते इत्यतः स्पृष्टं संसर्गः इति स्पर्शेषु उच्यते। परन्तु अत्र ईषद्विवृतं संसर्गः इत्युच्यते ऊष्मवर्णेषु। यतः तत्र यः अवयवः निर्दिष्टः तस्य मध्यभागः विवृतो भवति, स्पर्शनं न करोति, पार्श्वाभ्यां स्पर्शनं क्रियते। अतः मध्यभागेन अवकाशः वर्तते इत्यतः एवम् उत्क्षिप्तः यः वायुः सा तेन मध्यभागेन वर्णोच्चारणवेलायां बहिर्निर्गन्तुं प्रभवति। तत्र च मध्यभागः ईषद्वर्तते, अल्पतया वर्तते इति कारणेन वायोः निर्गमने क्लेशः भवति इत्यतः तत्र सङ्घर्षधर्मः कश्चन उत्पद्यते। अपि च यथा बाष्पस्थाल्याः ऊष्मा यदा निर्गच्छति तदा तस्य शब्दः यथा श्रूयते तथा अत्रापि श्रूयते इत्यतः एव एते ऊष्माणः इति उच्यन्ते। अतः एतेषाम् ऊष्मवर्णानां स्थानकरणव्यवस्था एवमेव वर्तते, स्पर्शस्थानेषु आनुपूर्व्येण इत्युक्तं। परन्तु इवं पश्यन्तु, ऊष्मवर्णास्तावत् षडूष्माणः इत्युक्तं। तत्र हकारस्य तु यद्यपि ऊष्मसंज्ञा वर्तते तच्च कारणान्तरेण वर्तते, परन्तु एतेषु विषयेषु वर्णोच्चारण उत्पादकधर्माः ये वर्तन्ते तेषु विषयेषु हकारः विलक्षणः एव। अतः तत्र जिह्वामौलीयः शकारः, षकारः, सकारः उपध्वानीयः इति
इति एतेषां पञ्चानां वर्णानामेव ऊष्मत्वं ग्राह्यं भवति। अतः एतेषां पञ्चानां वर्णानां पञ्चभिः स्पर्शवर्गैः सह समानस्थानकरणता भवति। यथा तत्र कवर्गे उक्तं हनुमूले जिह्वामूलेन स्पर्शनं क्रियते इति, एवमेव जिह्वामूलीयेपि जिह्वामूलेन हनुमूले स्पर्शनं क्रियते। अतएव तस्य वर्णस्य जिह्वामूलीयः इति संज्ञा, परन्तु तत्र करणमध्यं विवृतम् इति। अतः तत्र ईषद्विवृतं संसर्गः इति विशेषः अस्ति। एवमेव शकारे जिह्वामध्येन तालुनि स्पर्शनं क्रियते, अतः तदेव स्थानञ्च करणञ्च भवति, परन्तु ईषद्विवृतं संसर्गः इति। षकारे प्रतिवेष्टितं जिह्वाग्रं करणं, मूर्धास्थानम् ईषद्विवृतं संसर्गः। सकारे ऋजुभूतं जिह्वाग्रं करणम्, उत्तरदन्ताः स्थानम् ईषद्विवृतं संसर्गः। ततः परम् अन्ततः उपध्वानीयः इति यः उच्यते, तत्र ओष्ठयोः पूर्ववत् स्थानकरणत्वं तथैव वर्तते, परन्तु इति उच्चार्यमाणे ओष्ठयोर्मध्ये ईषद् तत्र अन्तरालं भवति इत्यतः तत्रापि ईषद्विवृतं संसर्गः इति। एवम् ऊष्मवर्णानाम् आनुपूर्व्येण स्थानकरणता उक्ता। अतएव अन्ते विसर्गसन्धिषु विसर्गस्य तस्मिन् स्पर्शवर्गे परतः तस्य स्पर्शवर्गस्य यः समानस्थानः ऊष्मा वर्तते तादृशम् ऊष्माणं विसर्गः आपद्यते इति अग्रे वक्ष्यते। भवतु प्रकृते ऊष्मवर्णानां हकारव्यतिरिक्तानां स्वरूपनिरूपणं कृतम्। अधुना अन्तस्थवर्णानां कुर्मः। जिह्वामध्यान्ताभ्यां तालुनि यकारे इत्युच्यते। पूर्वं तु चवर्गे जिह्वामध्येन तालुनि इत्युक्तम्, इदानीं जिह्वामध्यस्य अन्ताभ्याम् इत्युच्यते। जिह्वामध्यभागः यः वर्तते तत्र वामतः एकः अन्तः दक्षिणतश्च एकः अन्तः भवति, ताभ्याम् अन्ताभ्यां तालुनि स्पर्शनं कर्तव्यम् इत्युच्यते। अन्तभागश्च अल्पः एव, अतः ईषद्भागेन स्पर्शनं क्रियते। पूर्वम् ईषद्विवृतं भवति, ऊष्मवर्णेषु ईषद्भागेन स्पर्शनं न क्रियते इत्युक्तम्। इदानीम् अन्तस्थवर्णेषु ईषद्भागेन स्पर्शनं क्रियते इत्युच्यते। अतः एतेषु ईषत्स्पृष्टं संसर्गः इति वक्तुम् अवश्यं शक्यते। तत्र च अन्ताभ्याम् ईषत्स्पृष्टं क्रियते इत्येतत् द्रष्टव्यमस्ति। अतः य इति उच्चार्यमाणे जिह्वामध्यस्य अन्ताभ्यां तालुनि उपरि स्पर्शनं कर्तव्यम् इति। एवमेव ओष्ठान्ताभ्यां दन्तैर्वकारे इत्युच्यते। ओष्ठान्ताभ्यामिति अधरोष्ठस्य दन्ताभ्याम् उत्तरदन्तेषु स्पर्शनं कर्तव्यम् इति ज्ञायते, परन्तु अधरोष्ठस्य अन्तौ नाम वामदक्षिणौ अन्तौ न अत्र स्पर्शं कुरुतः। प्रत्युत ओष्ठस्य अन्तः एकः भागः वर्तते, बहिश्च वर्तते। तत्र कुत्र कुत्र अन्तर्भागस्य व्यापारः, कुत्र बहिर्भागस्य व्यापारः इत्ययं विषयः प्रातिशाख्यशिक्षाग्रन्थेषु विशेषेण उक्तः वर्तते। अतश्च व इति उच्चार्यमाणे अधरोष्ठस्य अन्तेन उत्तरदन्तेषु स्पर्शनं क्रियते इति वर्तते। अत्रापि अन्तेनैव ईषत्स्पृष्टं क्रियते इत्येतदनुसन्धेयम्। अतः परं रेफस्य विषयः उच्यते। अत्र सौक्ष्म्येण ज्ञातव्यमस्ति। सूत्रे तावत् रेफे जिह्वाग्रमध्येन प्रत्यग्दन्तमूलेभ्यः इत्युक्तम्। अत्र त्रिचतुराः विषयाः विशेषेण अवधेयाः भवन्ति। प्रथमतः अस्य स्थानम् अवधेयं भवति। शास्त्रान्तरे तावत् ऋटुरुषाणां मूर्धा इति यदेव टवर्गस्य षकारस्य च स्थानं मूर्धा इत्युक्तं, तदेव रेफस्यापि स्थानम् इत्युच्यते। परन्तु रेफस्य यद् लोकवेदसम्प्रदायप्रसिद्धम् उच्चारणं वर्तते, अत्र टवर्गे इव जिह्वाग्रेण प्रतिवेष्ट्य स्पर्शनं तु न क्रियते। अतः अत्र टवर्गे षकारे च यथा जिह्वाग्रेण प्रतिवेष्ट्य स्पर्शनं मूर्धनि क्रियते, तथा रेफस्य नास्ति इति ज्ञायते। अत्रापि सूत्रकारेण तत्र जिह्वाग्रस्य प्रतिवेष्टनमपि नोक्तं, मूर्धस्थानत्वमपि नोक्तं, न वा अन्येषु प्रातिशाख्येषु। वस्तुतः अन्येषु ऋग्वेदीयप्रातिशाख्ये या वाजसनेयप्रातिशाख्ये सामवेदीय ऋक्तन्तप्रातिशाख्ये च रेफस्य दन्तस्थानत्वम् अथवा दन्तमूलस्थानत्वम् इत्येव व्यपदेशः वर्तते। यद्यपि तथापि दन्तेषु उच्चारणं रेफस्य नातीव प्रसिद्धम्, अतः वस्तुतः दन्तस्य मूर्धनश्च मध्ये
यः पूर्वोक्तः बर्स्वसंज्ञकः अवयवः अस्ति तेषु बर्स्वेष्वेव रेफे जिह्वाग्रेण स्पर्शनं क्रियते इति तु सम्प्रदायानुगुणमपि भवति। अतः तत्र प्रातिशाख्यवचनमपि तत्र अनुगुणं भवति इत्यतः यानि अन्यादृशानि शिक्षावाक्यानि वर्तन्ते तेषाम् एवं परत्वं वक्तव्यं भवति। यथा कवर्गस्य कण्ठस्थानत्वे यथा सादृश्याद्वा सामीप्याद्वा इति वक्तव्यं तद्वत् अत्रापि उपपादनीयं वर्तते। प्रकृते तु तैत्तिरीयप्रातिशाख्ये स्पष्टतया प्रत्यग्दन्तमूलेभ्यः इत्युक्तं। दन्तमूलानि यानि उपरि वर्तन्ते तेभ्यः प्रत्यग्विद्यमाने बर्स्वसंज्ञके अवयवे जिह्वाग्रस्य मध्येन स्पर्शनं क्रियते इत्युच्यते। अतः एतस्य वर्णस्य स्थानं तावद् बर्स्वाः इत्ययं विषयः सम्यक् अवधेयः अस्ति। तत्र करणस्य निर्देशः द्वितीयतया अवगन्तव्यः अस्ति, जिह्वाग्रस्य मध्येन इति। पूर्वोक्तरीत्या अत्रापि ईषत् स्पृष्टमेव संसर्गः, जिह्वाग्रस्य सम्पूर्णस्य अत्र विनियोगः न क्रियते। प्रत्युत जिह्वाग्रस्य मध्यभागः यः सूक्ष्मः वर्तते तेन सूक्ष्मेण मध्यभागेनैव तत्र स्पर्शनं कर्तव्यम् इति ज्ञायते। अयं द्वितीयः विषयः। तृतीयः विषयः अस्ति रेफः इति अत्र निर्दिश्यते। अत्र अग्रे लकारस्य उच्चारणेपि दन्तमूलेषु च लकारे जिह्वाग्रमध्येन स्पर्शनं क्रियते इति। अत्रापि जिह्वाग्रस्य मध्येन ल इति स्पर्शनं क्रियते इति तु प्रत्यक्षमेव वर्तते। ईषदेव स्पर्शनं वर्तते इत्यतः अत्रापि ईषत् स्पृष्टमेव संसर्गः, परन्तु मध्ये ईषत् स्पृष्टं क्रियते। अथ च ल इति यथा तद्वत् ळ् इति अयं वर्णः अपि अस्यां तैत्तिरीयशाखायाम् आरण्यकादिषु वर्तते इत्यतः तस्यापि प्रसङ्गवशात् लक्षणं यद्यपि प्रातिशाख्येनोक्तं तथापि शिक्षासु उच्यते इत्यतः उच्यते। एवमेव यथा ल इत्यत्र जिह्वाग्रमध्यस्य करणत्वं तथा प्रतिवेष्टितजिह्वाग्रमध्यस्य करणत्वम् आदाय ळ् इति यथा टवर्गे मूर्धनि स्पर्शनं क्रियते एवं ळकारेपि स्पर्शनं क्रियते इति। एतावता अन्तस्थवर्णानां स्वरूपनिरूपणं कृतम्। ऊष्मवर्णानां तु पूर्वमेव कृतम्। अतः परं हकारस्य विसर्गस्य अनुस्वारस्य इत्येवं निरूपणं कर्तव्यं वर्तते। तत्र इदं सूत्रं भवति कण्ठस्थानौ हकारविसर्जनीयौ इति। इदम् अत्र किञ्चित् चिन्तनीयं। कण्ठस्य तावत् सर्वेषु वर्णेषु व्यापारः वर्तते एव। किमर्थं कण्ठस्थानौ हकारविसर्जनीयौ इति विशेषेण उच्यते इति। अत्र इदं कारणं भवति यत् हकारविसर्गयोः कण्ठं विहाय अन्यत्र कुत्रापि व्यापारो न विद्यते इति। अतः यथा पूर्वं स्पर्शवर्णेषु जिह्वाग्रादिभिः अङ्गैः स्पृष्टं नाम संसर्गः क्रियते अथवा ईषत् स्पृष्टम् ईषद् विवृतमिति यथा पूर्वं प्रतिपादितं, तथा अत्र हकारस्य उच्चारणे क्रियमाणे जिह्वायाः वा ओष्ठस्य वा यः कोऽपि व्यापारः नैव विद्यते। प्रत्युत ह इति एतावदेव उच्चारणं वर्तते। तत्र च यः पूर्वम् अनुप्रदानव्यापारः उक्तः तन्नाम कण्ठस्य संवरणं क्रियते, तन्मध्ये महाप्राणतया अधिकस्य वायोः प्रदेशेन कश्चन विशिष्टः शब्दः जायते, स एव तत्र हकारसंज्ञकम् अनुप्रदानमिति। वस्तुतः तद् हकारसंज्ञकम् अनुप्रदानञ्च हकारश्च एके एव। अनुप्रदानस्यैव निर्विशेषणस्य यत्र वर्णात्मना प्रयोगः क्रियते अत्र एतादृशं स्थलम् अस्ति। अतः ह इति अस्य वर्णस्य घोषवत्वं परं वर्तते, परन्तु तस्मात् कण्ठादतिरिच्य कस्मिन्नपि अवयवे तस्य व्यापारः कोऽपि नास्ति इति। एवमेव विसर्गस्य विषयेपि भूयान् श्वासः इति यत् पूर्वमुक्तं तादृशं भूयांसं श्वासमतिरिच्य श्वासानुप्रदाने एव महाप्राणतायाः संयोजनेन भूयान् श्वासः यः उत्पद्यते तम् अतिरिच्य न कोऽपि व्यापारः वर्तते। अतः कण्ठस्थानौ हकारविसर्जनीयौ इति तु समीचीनमेव भवति। परन्तु यद्यपि अनयोर्द्वयोर्वर्णयोः स्वरूपनिरूपणार्थं यस्य कस्यापि अतिरिक्तस्य अवयवस्य प्रयत्नस्य वा अपेक्षा नास्ति, तथापि अनयोर्द्वयोः समीपवर्तिना स्वरेण सख्यायता कदाचित् अनुभूयते। तथा हि रामः इत्युच्यमाने यः विसर्गः अस्ति सः अकारसदृश इव श्रूयते।
रामाः तत्र आकारसदृशैव हरिः गुरुः मातृः भवेः गोः इत्येतेषु स्थलेषु क्रमेण इकारेण उकारेण ऋकारस्य अन्त्यभागेन ततः परम् एकारेण ओकारेण च विसर्गस्य सादृश्यम् अनुभूयते। अतः एवमुच्यते एवं हकारस्य विषयेपि भवितुमर्हति। यद्यपि तथा स्पष्टतया नानुभूयते तथापि पार्श्ववर्तिस्वरसान्निध्यात् तस्य स्वरस्य उच्चारणाय यः प्रयत्नः वर्तते तादृशः प्रयत्नः हकारे विसर्गे च सच्छायतया श्रूयते इव इति कृत्वा तत्र एवमुच्यते उदयस्वरादिसंस्थानो हकार एकेषाम् इति। एकेषाम् आचार्याणां मतेन हकारः परस्वरादिसंस्थानः। उदयशब्दः परवाची अस्ति। उदयस्वरादिसंस्थानो नाम परस्वरादिसंस्थानः भवति इति। एवं पूर्वान्तसंस्थानो विसर्जनीयः इति। विसर्गस्य पूर्वेण स्वरेण सादृश्यं भवति इति एकेषाम् आचार्याणां मतम् इति। वस्तुतः तत् श्रूयते इति तु सम्प्रदाये अस्ति, परन्तु तद् अवश्यं श्रोतव्यम् इति तु निर्बन्धो नास्ति। किञ्च तत् श्रूयते वा न वा, यस्य वर्णस्य सादृश्यं श्रूयते इत्येतद् विसर्गे स्वरूपविशेषं तु न उत्पादयति। अतः एकेषामिति अत्र यदुक्तं तत् स्वरूपवर्णनपरमस्ति, परन्तु तस्य हकारे विसर्गे वा धर्मविशेषजनकत्वम् इत्येतद् नैव स्वीक्रियते। अत एव सर्वविधोपि एकैव विसर्गः इति स्वीक्रियते। किञ्च स्वराणां तावत् यद्यपि एतावत्पर्यन्तं स्थानकरणादिकम् अथवा अवयवानां प्रयत्नः नोक्तः, तद् इतः परं वक्ष्यते। ते प्रयत्नाः तत्समीपवर्तिनि हकारे विसर्गे च श्रूयन्ते इति एतद् अनुसन्धेयं भवति। एवमेव अनुस्वारेपि तत्र एकेषाम् अनुस्वारस्वरभक्त्योश्च इति सूत्रेण हन्वोः उपसंहारः कर्तव्यः इत्युच्यते। अनुस्वारस्य शुद्धं स्वरूपम् अस्माभिः सम्यक् अनुसन्धेयं वर्तते इति। एवम् अनुस्वारस्य शुद्धं स्वरूपमस्ति। प्रायेण बहवः इति यथा मकारस्य तथा अनुस्वारस्य उच्चारणं कुर्वन्ति। अन्ये च बहवः इति संस्कृतम् इति वक्तव्ये संस्कृतम् इति कदाचित् उच्चारणं क्रियते। अन्यैः संस्कृतम् इति उच्चारणं क्रियते। परन्तु मकारः नकारः इति अन्यौ एतौ वर्णौ, अनुस्वारश्च अन्यो वर्णः। अतः अनुस्वारस्य प्रातिस्विकं किञ्चित् स्वरूपम् अवश्यं भवति। तत्र च मकारे ओष्ठाभ्यां पवर्गे इत्युक्तत्वात् ओष्ठयोर्व्यापारो भवति। नकारे च दन्तेषु जिह्वाग्रस्य भवति। अनुस्वारस्य तु एतादृशो व्यापारो नास्ति। हनूद्वयं यद्वर्तते तयोः परस्परस्मिन् उपसंहारः कर्तव्यः इत्युच्यते सौ इति। अतः एतादृशम् अनुस्वारस्य उच्चारणं वर्तते। अत्रापि जिह्वादीनाम् अङ्गानां यः कोऽपि व्यापारो नास्ति इत्यतः पूर्वं हकारविसर्गयोरपि जिह्वादीनां व्यापारो नास्ति इत्यतः यथा अग्रे स्वरेषु वर्णेषु तत्र यस्य कस्यापि अङ्गस्य प्रतिरोधः नास्ति, तन्नाम वायुसञ्चारस्य प्रतिरोधः नास्ति, तद्वत् अत्रापि वर्तते इति कारणेन विवृतं नाम संसर्गः इति वक्तव्यं भवति। विवृतं नाम तत्र वायोः सञ्चारमार्गः विवृत एव वर्तते, येन केनापि अवयवेन तत्र उपरोधो न क्रियते इति। एतावन्तः वर्णाः उक्ताः। अतः परं नासिक्याः अथवा यमाः इति अन्ये वर्णाः सन्ति, ते उच्यन्ते। स्पर्शादनुत्तमादुत्तमपरादानुपूर्व्यान् नासिक्याः इति सूत्रं भवति। यथा प्रयत्नः इति उच्चारणे क्रियमाणे, रुक्मः इति उच्चारणे क्रियमाणे अननुनासिकस्य वर्णस्य स्पर्शवर्णस्य अनुनासिकेन स्पर्शवर्णेन सह यदा समभिव्याहारो भवति तादृशस्थले तयोर्द्वयोर्मध्ये किं भवति इति किञ्चित् चिन्त्यते। दृश्यताम् अनुनासिको यो वर्णः तत्र तावत् नासिकास्थानं निरुद्धं भवति इति पूर्वमेव उक्तं। यश्च अनुनासिको वर्णः तत्र तद्विवृतं भवति इत्यपि उक्तं। तयोर्मध्ये किं जायते, अवश्यं काचन अन्तरालावस्था भवति यत्र तद् नासिकास्थानम् अर्धविवृतं भवति अथवा संवृतम् इति वक्तुं शक्यते। एतादृशी अर्धविवृतता या वर्तते सा अर्धानुनासिकता अस्य नासिक्यवर्णस्य अथवा यमवर्णस्य विशेषो भवति। तत्र पूर्वस्य स्पर्शवर्गस्य कदाचित् सादृश्यं भवति। तत्र नासिक्या नासिकास्थानाः इत्युच्यते। मुखनासिक्या वा इति अपरः पक्षः उच्यते।
वर्गवच्चैषु यस्य वर्गस्य उच्चारणात् परं नासिक्यस्य उच्चारणं भवति तस्य वर्गस्य तत्र सादृश्यं भवति तस्य वर्गस्य स्थानकरणप्रयत्नः तत्रापि अनुसन्धेयो भवति परन्तु तत्र अर्धानुनासिकत्वम् इति विशेषः इति अतः परं स्वरभक्तिः इत्यपि कश्चन वर्णः उच्यते इदानीम् ऋकारस्य स्वरूपम् एतत् प्रसङ्गेन वक्तव्यमस्ति ऋकारस्य स्वरूपं हि श्लिष्टं पादचतुष्टयं पादेषु तेषु विज्ञेयौ आदौ अन्ते स्वरात्मकौ अणुरेफस्य मध्ये द्वौ विज्ञेयौ व्यञ्जनात्मकौ इति शिक्षावाक्यं भवति ऋ इति एकमात्रे अस्मिन् ऋकारे आदौ अन्ते च स्वरांशः कश्चन वर्तते एतच्च अनुभूयते विशेषेण दीर्घे उच्चार्यमाणे ऋ पितॄणाम् इत्यादौ इति अयम् उच्चारणविशेषः अस्माभिरनुभूयते तस्य उच्चारणविशेषस्य मात्रापादं यावत् श्रवणं भवति ऋकारस्य आदौ अन्ते च मध्ये रेफस्य अर्धमात्रा श्रवणं भवति इदं ऋकारस्य स्वरूपम् एवमेव अलकारस्य स्वरूपं वर्तते मध्ये तु रेफस्य स्थाने लकारो भवति इति अतः अत्र यद्वर्तते अस्य स्वरूपं ऋकारस्य लकारस्य च अत्र पूर्वार्धम् उत्तरार्धमिति अर्धद्वयं प्रकल्प्य तस्य उच्चारणं कर्तव्यम् इत्युच्यते शिक्षाग्रन्थेषु अयं विस्तरो वर्तते सूत्रकारेण तावत् एतावन्मात्रम् उच्यते रेफोष्पसंयोगे रेफस्वरभक्तिः इति रेफोष्पसंयोगे सति रेफात् परम् ऊष्मवर्णे सति यथा दर्शः इति तत्र दर्शः इति यथा अन्यत्र उच्चारणं तथा न क्रियते प्रत्युत तस्माद् रेफात् परम् ईषदिव मध्ये यथा ऋकारे स्वरवर्णः श्रूयते एवं दर्शः इति उच्चारणं कर्तव्यम् इति एवं बर्हिः इति उच्चारणं कर्तव्यम् इति उच्यते अतः रेफस्य ऊष्मवर्णेन संयोगे रेफस्य एतादृशः उच्चारणविशेषो भवति इति अयञ्च स्वरभक्तिः वर्णान्तरं भवति वा न वा इति तैत्तिरीयप्रातिशाख्यस्य व्याख्यानद्वयं यत् पूर्वमुक्तं तयोर्मध्ये मतभेदः वर्तते इत्यास्तामेतत् प्रकृते स्वरवर्णानां स्थानादिकं वक्तव्यम् अत्र च इदं वक्तव्यमस्ति प्रथमतः उत्सर्गनियमाः केचन उच्यन्ते तत्रापि ओष्ठस्य हन्वोः जिह्वायाः इति त्रयाणाम् अवयवानां व्यापारः स्वरवर्णेषु वक्तव्यः अस्ति अतः एतेषां मध्येपि एकः अवयवः अन्यस्मिन् स्पर्शं करोति इति नैव वर्तते अत एव स्थानकरणव्यवस्था तथा सुखेन वक्तुं न शक्यते इति पूर्वमुक्तं यद्यपि सूत्रकारेण तदर्थमपि लक्षणं प्रणीतं यत्र उपसंहरति येन उपसंहरति इति लक्षणं प्रणीतम् उपसंहरति नाम समीपं नयति इत्यर्थः परन्तु एतदपेक्षया जिह्वायाः ओष्ठयोः हन्वोः इति एवम् अङ्गत्रयस्य व्यापाराः कथं भवन्ति इति अनुसन्धानं कुर्मश्चेत् स्पष्टतरकल्पना लभ्यते तत्र सामान्यनियमः उच्यते अनादेशे प्रण्यस्ता जिह्वा इति यदा कश्चन व्यापारविशेषो नोच्यते तदा जिह्वा प्रसारिता प्रण्यस्ता इति शब्दप्रयोगः क्रियते एवम् अकारवदोष्ठौ इति अकारे यथा इति उच्चार्यमाणे ओष्ठौ प्रायेण समीपवर्तिनौ भवतः न तु अतीव समीपवर्तिनौ मध्यमरूपेण भवतः तद्वद् ओष्ठौ भवतः एवमेव स्वरस्याद् हनु अपि तथैव भवतः इति अयं सामान्यनियमः अतः परं विशेषः वक्तव्यः अस्ति पश्यन्तु अयं सामान्यनियमः यः वर्तते अयं च अकारस्य स्वरूपम् एतादृशमेव वर्तते अ इत्युच्यमाने जिह्वायाः कोऽपि व्यापारो नास्ति ओष्ठहनु एवं परस्परं सामीप्येन ध्रियते इति तदर्थं सूत्रमुक्तम् अवर्णे ओष्ठहनु नात्युपसंहृतं नातिव्यस्तम् इति अवर्णे इति पूर्वोक्तरीत्या अकारस्य आकारस्य च त्रयाणां ग्रहणं भवति तत्र अकारे ह्रस्वे तावत् ओष्ठौ यौ वर्तेते तौ परस्परं निकटे भवतः न अत्यन्तम् उपसंहृतौ भवतः इत्युच्यते एवमेव हनु अपि परस्परं तथैव भवतः इत्युच्यते आकारे प्लुते च परस्परस्माद् व्यस्ते भवतः इत्युच्यते आ इति उच्चारणम् अ इति उच्चारणं च परिशीलयामश्चेत् स्पष्टतया इदम् अस्माभिः ज्ञातुं शक्यते तत्र अ इति उच्चार्यमाणे यथा वर्तते सः उत्सर्गनियमः इति पूर्वमुक्तम् आकारस्य च स्वरूपमनेन उक्तमेव अत्र जिह्वा प्रण्यस्ता भवति ओष्ठान्वोः किञ्चित् व्यस्तत्वं वर्तते इति तालौ जिह्वा मध्यमिवर्णे इत्युच्यते
तत्र इकारस्य उच्चारणे इवर्णस्य उच्चारणे कर्तव्ये जिह्वामध्यस्य तालुनः समीपे नयनं भवति। अत एव शास्त्रान्तरेषु तालु अस्य स्थानम् इत्युच्यते। अतः तादृशः प्रयत्नः इवर्णे क्रियते इति। एकारे च इति। एकारेपि जिह्वामध्यस्य तालु समीपत्वं भवति, परन्तु अत्यन्तसमीपत्वं न भवति। कुतः? ईषत्प्रकृष्टावेकारे इति। ये एते हनु वर्तेते एते एकारे ईषत्प्रकृष्टे भवतः ईषत्प्रकृष्टावेकारे इत्युच्यते। यौ ओष्ठौ भवतः एतौ ओष्ठौ एकारे ए इति ईषदिव एवं तिर्यग्भावेन प्रसारितौ भवतः। ततः परं हन्वोरपि तस्मात् व्यस्तत्वं वर्तते। इदम् एकारस्य स्वरूपम्। इवर्णे तावत् एकारस्य यथा तालुनः सामीप्येन जिह्वामध्यं वर्तते तथा इवर्णे अस्ति, परन्तु तत्र हन्वाः व्यस्तत्वं नास्ति, नैकट्यं वर्तते। एकारे तु व्यस्तत्वमस्ति इति विशेषः। अतः परम् ओष्ठोपसंहार उवर्णे इत्युच्यते। उ इत्युच्चार्यमाणे ओष्ठयोः परस्परं नैकट्यं भवति। ओकारे च इति। ओकारेपि तथैव भवति, परन्तु तत्रापि पूर्ववत् हन्वाः व्यस्तत्वं वर्तते इति। अतः परं ऋकारादीनां योऽयं स्वरांशः पूर्वमुक्तः तस्य प्रयत्नः उच्यते। उपसंहृततरे च जिह्वाग्रं ऋकारर्कारल्कारेषु भर्स्वेषु उपसंहरति इति। हन्वोः उपसंहृतत्वं भवति, तत्र जिह्वाग्रस्य भर्स्वसामीप्यं भवति इति। पूर्वमुक्तं रेफस्य भर्स्वाः स्थानमिति। लकारस्यापि तन्निकटमेव स्थानं वर्तते। अतः ऋकारे ऋकारे अलकारे च यः स्वरांशो विद्यते तस्मिन् एवं जिह्वाग्रस्य भर्स्वानां निकटे अवस्थानं भवति इत्युच्यते। एतावता स्वरवर्णानां केषाञ्चन निरूपणं कृतं। द्वौ वर्णौ अवशिष्टौ स्तः ऐकारः औकारः इति। तत्र ऐकारस्य उच्चारणे पूर्वार्धे अकारार्धम् ऐकारौकारयोरादिः इति अकारस्य यथा उच्चारणं तथा अर्धमात्राकालं यावत् ऐ इति उच्चार्यमाणे भवति। औ इत्यत्र च भवति इत्युच्यते। ऐकारः औकारः एतौ द्वौ द्विमात्रिकौ इति तु वयं जानीमः। अतः सार्धैकमात्रा अवशिष्टा। इकारः अध्यर्थः पूर्वस्य शेषः उकारस्तूत्तरस्य इति सूत्रं भवति। पूर्वस्मिन् तन्नाम ऐकारे इकारः अध्यर्धमात्रः शेषो भवति। अध्यर्धम् इति सार्धैकमित्यर्थः। तद्वत् उकारस्य च सार्धैकमात्राकारेण उच्चारणम् औकारे भवति इति। एवञ्च उकारस्य इकारस्य उकारस्य च पूर्वं यद् व्याख्यानं कृतं तेनैव एतौ द्वौ व्याख्यातौ भवतः इति। एतावता पूर्वोक्तानां सर्वेषामपि वर्णानां विशेषधर्माः सर्वेप्युक्ताः भवन्ति इति द्वितीयः अयं पाठः अवसितो भवति। अधुना अस्मिन् द्वितीये पाठे परिशीलितानां विषयाणां संक्षेपः प्रस्तूयते। व्यञ्जनानाम् उच्चारणे एकेन अङ्गेन अपरस्मिन् अङ्गे स्पर्शनं क्रियते इति स्पष्टतया ज्ञायते। अतः तत्र स्थानकरणव्यवस्था सम्यक्तया वक्तुं शक्यते। क्रमेण कवर्ग चवर्ग टवर्ग तवर्ग पवर्गेषु जिह्वामूलस्य जिह्वामध्यस्य प्रतिवेष्टितजिह्वाग्रस्य जिह्वाग्रस्य ओष्ठयोश्च करणत्वं। तत्र च क्रमेण हनुमूलस्य तालुनः मूर्धनः उत्तरदन्तानाम् ओष्ठयोश्च स्थानत्वं भवति इत्युक्तम्। एतेषु स्थानेष्वेव हकारवर्जिताः पञ्च ऊष्माणः क्रमेण भवन्ति इत्यपि उक्तम्। यकारस्य वकारस्य च उच्चारणे कर्तव्ये तेन तेन अङ्गेन स्वेन अन्त्यभागेन ईषत्स्पर्शनं क्रियते। अतः ईषत्स्पृष्टं संसर्गः इत्युक्तं। रेफे तावत् विलक्षणः प्रयत्नः अस्ति, असकृत्ताडनरूपः प्रयत्नः। तथा लकारे ळकारे च मध्येन स्पर्शनं क्रियते इत्ययं विलक्षणः अन्यः प्रयत्नः वर्तते। तत्र मध्येन ईषत्स्पृष्टं प्रयत्नः अस्ति इत्युक्तं। हकारे विसर्गे च अनुस्वारे च तावत् जिह्वादीनाम् अङ्गानां व्यापारो नास्ति, अतः तत्र विवृतसंसर्गः भवति इत्युक्तं। कण्ठस्थानौ हकारविसर्जनीयौ इति केवलानुप्रदानत्वमेव अनयोर्द्वयोर्वर्णयोर्भवति इत्यपि अयं विषयः प्रतिपादितः। अर्धानुनासिकाः यमसंज्ञकाः अथवा नासिक्याः इत्युच्यमानाः वर्णाः वर्तन्ते। अपि च रेफस्य स्वरभक्तिः इत्ययं धर्मविशेषः ऊष्मसंयोगे भवति इत्येते विषयाः उक्ताः। मात्राव्यवस्था च उक्ता। तत्र
आधुनिकमानेन सेकेण्ड् इत्यस्य पञ्चमभागः आधुनिकरीत्या वक्तव्यं चेत् 0.2 सेकेण्ड् इति यदिदमुच्यते अयं कालः मात्राशब्दवाच्यः भवति इति एतावन्तः विषयाः अस्मिन् द्वितीये तैत्तिरीयप्रातिशाख्यपाठे प्रतिपादिताः। एतावता भवतां तैत्तिरीयप्रातिशाख्यस्य अस्माकं प्राचीनस्य सर्वस्यापि शास्त्रमहिम्नश्च अवगतौ उपकारः स्यादिति विभावयामः। धन्यवादाः।